श्री पतञ्जलिकृत नटराजस्तोत्रम्। श्री पतञ्जलिकृत नटराजस्तोत्रम्। सदञ्चितमुदञ्चित निकुञ्चित पदं जल जलं चलित मञ्जुकटकम् पदञ्जलि दृगञ्जन मनञ्जनमचञ्चल पदं जनन भञ्जनकरम् कदम्बरुचिमम्बरवसं परममम्बुद कदम्ब कविडम्बकगलम् चिदम्बुदि मणिम्बुद हृदम्बुज रविं परचिदम्बरनटं हृदि भज। हरं त्रिपुरभञ्जनमनन्तकृतकङ्कणमकण्ठदयमन्तरहितम् विरिञ्चि सुरसंहति पुरन्दर विचिञ्चितपदं तरुणचन्द्रमकुटम् परं पद विखण्डितयमम्बसितमण्डिततनुं मदनवञ्चनपरम् चिरन्तनममुं प्रणवसञ्चितनिधिं परचिदम्बरनटं हृदि भज। अवन्तमखिलं जगदभङ्गगुणतुङ्गममतं धृतविदुं सुरसरित तरङ्गनिकुरुम्बधृतिलम्पटजटं शमनडम्बसुहरं भवहरं शिवं दशदिगन्तरविजृम्भितकरं करलसनृगशिशुं पशुपतिम् हरं शशिधनञ्जय पतङ्गनयनं परचिदम्बरनटं हृदि भज। अनन्तनवरत्नविलसत्कटककिङ्किणि जलं जल जलं जलरवम् मुकुन्दविधिहस्तगतमद्दललयध्वनिधिमिद्दिमितनर्तनपदम् शकुन्तरतबर्हिरतनन्दिमुखभृङ्गिरिटिसङ्गनिकटम् सनन्दसनकप्रमुखवन्दितपदं परचिदम्बरनटं हृदि भज। अनन्तमहसं त्रिदशवन्द्यचरणं मुनिहृदन्तरवसन्तममलं कबन्धवियदिन्द्ववनिगन्धवहवन्हिमकबन्धुरविभञ्जुवपुषम् अनन्तविभवं त्रिजगन्तरमणिं त्रिनयनं त्रिपुरखण्डनपरम् सनन्दमुनिवन्दितपदं सकरुणं परचिदम्बरनटं हृदि भज। अचिन्त्यमलिवृन्दरुचिबन्धुरगलं कुरितकुन्दनिकुरुम्बधवलं मुकुन्दसुरवृन्दबलहन्तृकृतवन्दनलसन्तमहिकुण्डलधरम् अकम्पमनुकम्पितरतिं सुजनमङ्गलनिधिं गजहरं पशुपतिं धनञ्जयनुतं प्रणतरञ्जनपरं परचिदम्बरनटं हृदि भज। परं सुरवरं पुरहरं पशुपतिं जनितदन्तिमुखषण्मुखममुं मृडं कनकपिङ्गलजटं सनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्गमनसं जलधिजन्मकरलं कवलयन्तमतुलं गुणनिधिं सनन्दवरदं शमितमिन्दुवदनं परचिदम्बरनटं हृदि भज। अजं क्षितिरतं भुजगपुङ्गवगुणं कनकशृङ्गिधनुषं करलसत् कुरङ्गपृथुटङ्गपरशुं रुचिरकुङ्कुमरुचिं डमरुकं च ददतमम् मुकुन्दविशिखं नमदवन्द्यफलदं निगमवृन्दतुरगं निरुपमं सचण्डिकममुं झटिति संहृतपुरं परचिदम्बरनटं हृदि भज। अनङ्गपरिपन्थिनमजं क्षितिदुरन्दरमलं करुणयन्तमखिलं ज्वलन्तमनलं ददतमन्तकरिपुं सततमिन्द्रसुरवन्दितपदम् उदञ्चदरविन्दकुलबन्धुशतबिम्बरुचि सुगन्तिवपुषं पदञ्जलिनुतं प्रणवपञ्चरशुकं परचिदम्बरनटं हृदि भज। इति स्तवममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति यः कृतमुखः सदः प्रभुपदद्वितयदर्शनपदं सुललितं चरणशृङ्गरहितं सरः प्रभवसम्भव हरित्पतिहरिप्रमुखदिव्यनुतशङ्करपदं स गच्छति परं न तु जनुर्जलनिधिं परमदुःखजनकं दुरितदम्। इति श्रीपतञ्जलिमुनि। प्रणीतं चरणशृङ्गरहित நடராஜஸ்தோத்திரம் சம்பூர்ணம். ஸ்ரீ சிவகாம சுந்தரி அஷ்டகம் சொல்லலாம். புண்டரீக முனிவரால் ஏற்றப்பட்ட இந்த ஸ்துதியை சொல்பவர்களுக்கு புண்டரீக புறநாயகியாக விளங்குபவளும் சிவலோக நாயகியும் மகேஸ்வரியுமான சிவகாம சுந்தரி அவரவர் விருப்பத்தை அளிப்பாள் என்பது நிச்சயம் என்பதாக இந்த ஸ்தோத்திர பலஸ்ருதி சொல்கிறது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ சிவகாம சுந்தரி அஷ்டகம். पुण्डरीकपुरमध्यवासिनीं नृत्तराजसहधर्मचारिणीम् अद्रिराजतनयां दिने दिने चिन्तयामि शिवकामसुन्दरीं ब्रह्मविष्णुमुखरामरेडितां बाहुपद्मशुकवत्सशोभितां बाहुलेयकलबाणनात्मजां चिन्तयामि शिवकामसुन्दरीं वेदशीर्षविनुतात्मवै वैभवां वाञ्छितार्थफलदानतत्परां व्याससूनुमुखतापसार्चितां चिन्तयामि शिवकामसुन्दरीं दिव्यरत्नमणिभूषणाम्बरां देवराजमहिलादिसंवृतां दानवारिसहजां दयानिधिं चिन्तयामि शिवकामसुन्दरीं षोडशार्णपरदेवतामुमां पञ्चबाणनिचयोद्भवेक्षणां पारिजाततरुमूलमण्डपां चिन्तयामि शिवकामसुन्दरीं विश्वयोनिममलामनुत्तमां वाग्विलासफलदां विचक्षणां वारिवाहसदृशालकाम्बरां चिन्तयामि शिवकामसुन्दरीं नन्दिकेशविनुतात्मवैभवां नाममन्त्रजपकृत्सुखप्रदां नाशहीनपददां नटेश्वरीं चिन्तयामि शिवकामसुन्दरीं सोमसूर्यहुतभुक्त्रिलोचनां शर्वमोहनकरीं सुदीडितां सत्रिवर्गपरमात्मसौखदां चिन्तयामि शिवकामसुन्दरीं पुण्डरीकचरणर्षिणा कृतं स्तोत्रमेतदगहं पठन्ति ये पुण्डरीकपुरनायिकाम्बिका यच्चतिष्ठमखिलं महेश्वरी। इति श्री शिवकामसुन्दरी अष्टकं सम्पूर्णं। श्री गुरुभ्यो नमः।